संत महात्माओं के दर्शन मात्र से ही पुण्य फल की प्राप्ति होती है, क्योंकि संत महात्मा तीर्थ के समान पवित्र होते हैं। तीर्थ का सुपरिणाम तो संभवतः समय आने पर प्राप्त होता है, किंतु संतों की सद्गति का सुपरिणाम तुरंत ही प्राप्त हो जाता है। The saints are pure like sacred places. Hence, their contact is considered highly auspicious. Pilgrimage to holy places may yield results over time, but being amidst saints bestows immediate blessings. सुभाषितेन सज्जन संगति माहात्म्यं समीक्ष्य देश विदेशेषु च समाचर्यमाणानां गतिविधीनामपि भवति महती भूमिका। एतदर्थं तु एव अस्माकम् अग्रिमः प्रवाही वार्ताक्रमः अत्र सुनियतः अस्ति। समीक्षकाः गतसप्ताहावधौ समाचरिताः संकलिताः च प्रमुखगतिविधयः साम्प्रतं प्रसार्यन्ते। प्रधानमन्त्री नरेन्द्र मोदी लाओ पीडीआर इत्यत्र नवदशे पूर्वैष्या शिखर सम्मेलने भागं गृहीतवान्। एतस्मिन् अवसरे प्रधानमन्त्री मोदी ग्लोबल साउथ इत्यत्र संघर्षाणां गभीर प्रभावं प्रकाशितवान्। अथ उक्तवान् यत् विश्वे संघर्षाणां शान्तिपूर्णरीत्या समाधानाय मानवीय दृष्टिकोणाधारितः संवादः कूटनीतिमार्गः च स्वीकरणीये। विधानसभा निर्वाचनेषु हरियाणा राज्ये अजस्रं तृतीयवारं भाजपा इत्येतस्य दलस्य जयः। निर्वाचने 48 विधानसभासनेषु भाजपा दलेन विजयः अवाप्तः। जम्मू कश्मीर विशिष्टानुच्छेदस्य अपाकरणानन्तरं समाचरिते विधानसभा निर्वाचने नेशनल कॉन्फरेंस इति संयुतिः 49 आसनानि विजितवती। नेशनल कॉन्फरेंस इति दलस्य प्रमुखः डॉक्टर फारूक अब्दुल्ला इत्येषः कथितवान् यत् प्रदेशे अग्रिमः मुख्यमन्त्री उमर अब्दुल्ला इत्येषः एव भविष्यति। मुख्यमंत्री योगी आदित्यनाथ प्रयागराजस्थले आयोक्ष्यमाणाय आगामिने महाकुंभाय प्रतीक चिह्नम् अनावृतवान्। सहैव असौ वैभवफलकम् अथ तन्त्रांशम् इत्येते अपि लोकार्पितवान्। सहैव मुख्यमंत्री योगी आदित्यनाथः 25-उत्तर-2000 वर्षे आयोक्ष्यमाणस्य महाकुंभस्य सज्जता विषये समीक्षोपवेशनमपि तत्र कृतवान्। नवदिल्ल्याम् आयोजिते राष्ट्रिय चलचित्र पुरस्कार समारोहे मिथुन चक्रवर्ती इत्येतस्मै दादा साहेब फाल्के पुरस्कारः प्रदत्तः गतः। एतस्मिन् अवसरे मिथुन चक्रवर्ती इत्यसौ चलचित्र जगता सम्बद्धान् अनुभवान् विज्ञापितवान्। न्यूजीलैंड दल विरुद्धं त्रिस्पर्धात्मिकायै श्रृंखलायै 15 सदस्यीय भारतीय दलस्य जाता घोषणा। जसप्रीत बुमराहः उपदलनायकत्वेन घोषितः। नागपुरे स्थिते राष्ट्रिय स्वयंसेवक संघस्य मुख्यालये विजयादशमी पर्व आमानितं गतम्। अत्रावसरे संघ प्रमुखः डॉक्टर मोहन भागवतः शस्त्रपूजनं कृतवान्। अवधेयं यत् राष्ट्रिय स्वयंसेवक संघाय दिनमिदम् अतीव महत्वपूर्णम् अस्ति, यतोहि एतस्मिन्नेव दिने राष्ट्रिय स्वयंसेवक संघस्य स्थापना सञ्जाता आसीत्। प्रवाहे वार्ताभिः स्पष्टमिदं यत् सहस्रवर्षपुरातनस्य साहित्यस्य संरक्षणदिशि साम्प्रतमपि आवश्यकाः पदक्रमाः उत्थाप्यन्ते। जानाति किमर्थम्? अहं तु जानामि। दर्शकाः तावत् सूचनीयाः। दर्शकाः सहस्रवर्षपुरातनग्रन्थेषु उपवर्णिताः उपदेशाः विविध विषयाः च सन्ति वर्तमान समये अपि तथैव आश्रयणीयाः। अत एव तु केन्द्र प्रशासनेन नातिचिरमेव गृहीतः भाषा साहित्य संरक्षणपरः बृहत्तमः निर्णयः। तावत् इतोधिकं ज्ञातुं पश्यन्तु शास्त्रीय भाषात्वेन घोषितं पाली प्राकृत भाषा साहित्याधारितं वृत्तविशेषम् एतम्। मनोभावाभिव्यक्तेः सुदृढ़ साधन साधिका अथ साहित्य संरक्षिका हि भवति भाषा। अनेकासु भाषासु अन्यतमं विशाल साहित्य संभृतं पाली प्राकृतेति भाषा द्वयमपि अस्ति। प्राचीन कालतः एव जनभाषात्वेन अथ समृद्ध साहित्य संपोषकत्वेन सुविख्यातम्। पाली प्राकृतेति भाषा द्वये अपि लिखितं समृद्धं साहित्य शास्त्र संरक्षण संवर्धनं विचिन्त्यैव केन्द्र प्रशासनेन एतत् प्राचीन भाषा द्वयमपि शास्त्रीय भाषात्वेन संघोषितम्। बहुत बड़ा फैसला लिया गया है। मराठी, पाली, प्राकृत
असमीज और बंगाली, इन 5 लैंग्वेजेस को क्लासिकल लैंग्वेजेस का दर्जा दिया गया है। भारतीयार्य भाषा परिवारस्य अंतर्गतं पाली प्राकृत भाषा द्वयं प्राचीनतमासु भाषासु परिगण्यते। तावत् प्रकृत्या स्वभावेन सिद्धं प्राकृतं, प्रकृतीनां जनसाधारण जनानाम् इदम् इति प्राकृतम्। प्राकृत भाषा अति प्राचीना भाषा अस्ति। तीर्थंकर भगवान् महावीरः महात्मा बुद्धः च अस्यां लोकप्रिय भाषायां प्रचारं कृतवन्तौ आस्ताम्। अद्यत्वे जैन तीर्थंकर भगवतः तीर्थंकर महावीरस्य 12 प्राकृत भाषायाम् अस्ति। बुद्धवचनं पाली भाषायां च उपलभ्यन्ते। ये 2,000 वर्षाः पुराणाः सन्ति। सम्राट् अशोकस्य कलिंग नरेश खारवेलस्य च शिलालेखाः प्राकृत भाषायाम् अपि सन्ति। ये समान रूपेण प्राचीनाः सन्ति। एतदनु प्राकृत भाषा तदीयं विपुल साहित्यमपि जनसामान्य संस्कृत्या अस्ति समृद्धमिति सिद्धमेव। जैन तीर्थंकरादिभिः तदीयानुयायिभिः च सम्पोषितं दार्शनिकं कथात्मकं चालेकविधं साहित्यं काव्य नाटक स्तोत्रोपन्यासादयः ग्रन्थाः अपि प्राकृत भाषायामेव सन्ति उपनिबद्धाः। तावत् पाली भाषायां संरचितेन धर्मदर्शन साहित्य लौकिक परंपरा संभृतेन साहित्येन अपि संस्कृतिः नूनं हि परिपालिता। वस्तुतः बुद्धवचनानां पालनकारणेनैव पालीति अस्ति सिद्धा। तावत् पाली भाषायामेव लिखितः भगवतः बुद्धस्य उपदेश संग्राहकः त्रिपिटक इत्याख्यः प्राचीनतमः प्रामाणिकः च प्रमुख बौद्ध धर्म ग्रन्थः पाली भाषायामेव अस्ति उपनिबद्धः। ब्राह्मी लिप्यां पाली प्राकृत भाषयोः लिखिताः जैन बौद्ध धर्म सम्बद्धाः उपदेशाः प्राचीन शिलालेखेषु साम्प्रतमपि अवलोक्यन्ते इति द्वयोः भाषयोः जनभाषात्वं परिघोषयति। संस्कृतेन समं साम्यं भजमाने पाली प्राकृत इति भाषाद्वये लिखिताः मानव मूल्य नैतिकादर्श शिक्षा संभृताः उपदेशाः वर्तमान समये अपि निश्चयेन जनजीवनं सम्प्रेरयन्ति। वार्तावली वृत्तं डीडी न्यूज़। अभिव्यक्तेः साधिका भाषा एव भवति साहित्य संवर्धिका अथ संस्कृति संसाधिका अपि। निश्चयेन ज्ञान विज्ञान संपोषिका हि भवति भाषा। अस्तु, इदानीम् अग्रे सरामः अथ तृतीय प्रभागं प्रस्तुमः। वीक्षकाः, साक्षात् कार्यक्रमे अद्य पाली भाषायां लिखिते साहित्य विषये अथ संस्कृतेन समं पाली भाषायाः महत्त्वं प्रतिपादयितुं विराजते पाली भाषायाः विद्वान् वरिष्ठाचार्यः डॉक्टर प्रफुल्ल गढपालः। आचार्यवर्य, वार्तावली कार्यक्रमे भवतां हार्दं स्वागतमस्तु। नमो नमः। नमस्कारः। भवद्भिः वार्तावली कार्यक्रमे अहम् आहूतः अस्मि, तस्मात् अहं बहून् धन्यवादान् प्रकटयामि। आचार्यवर्य, सर्वादौ अहं प्रष्टुमिच्छामि यत् पाली प्राकृत भाषायोः शास्त्रीय भाषात्वेन प्रतिष्ठापना जाता। कथम् अनुभूयते भवता? प्रशासनेन कृतस्य एतस्य कार्यस्थ पाली विद्वत् समाजे का नाम प्रतिक्रिया वर्तते? सर्वेपि पाली भाषा अध्येतारः पुनः प्राकृत भाषा अध्येतारः भारत सर्वकारस्य विशेषतः प्रधानमन्त्रिणः श्री नरेन्द्र मोदी महोदयस्य बहु एतस्य कार्यं प्रति बहु उत्साहिनः सन्ति। धन्यवादान् च प्रकटयन्तः सन्ति, कृतज्ञतां च ज्ञापयन्तः सन्ति सर्वेपि। एतत् सर्वं ज्ञात्वा अहं तु व्यक्तिगतरूपेण अत्यन्तं प्रसन्नतां प्रकटयामि। बहु प्रसन्नः अस्मि। विद्वत् समाजः प्रसन्नः अस्ति अद्य एतत् सर्वं दृष्ट्वा ज्ञात्वा च।